नमः सर्वेभ्यः। अद्य अस्माकं विषयः वर्तते अथेष्टकालिकगृहसाधनम् इति। इष्टकालिकगृहसाधनं नाम इष्टकालः यः प्राप्तः अस्माभिः तस्मिन् काले ग्रहाः कस्मिन् रासौ कस्मिन् अंशे अथवा कासु कलासु तस्य साधनम् अत्र कर्तव्यमिति। तदर्थं सूत्रमस्ति धनचालनं यद्वा ऋणचालनं। यदि इन्द्रः गत्या संगुण्यते एवञ्च षष्टिः इति संख्यया विभज्यते तर्हि स्पष्टग्रहः आयाति इति। सरलमस्ति सूत्रं, कठिनं नास्ति। इदानीं किञ्चित् सूत्रविषये पठामः। अत्र पद्यमपि एकं वर्तते, किञ्चित् लिखितमस्ति पद्यं मया। गतैष्यदिवसाद्येन गतिर्विघ्नी खषडहृता लब्धमंसादिना शोध्यं योज्यं स्पष्टो भवेद् ग्रहः इति एकं पद्यं वर्तते। अस्य पद्यस्य आशयः अयमेव अस्ति, अस्माभिः लिखितमस्ति अत्र। तत्र किञ्चित् पद्यस्य अहं विश्लेषणं करोमि। गतैष्यदिवसाद्येन अस्मिन् पदे धनचालनं ऋणचालनम् इत्यस्य विषये उक्तमस्ति। नाम गतदिवसाद्येन यद्वा ऐष्यदिवसाद्येन इति अर्थः ग्राह्यः अत्र। गतैष्यदिवसाद्येन अत्र दिवसाद्यः अत्र एवमस्ति। पञ्चाङ्गेषु पूर्वं किं भवति स्म, यदि अस्माभिः ग्रहस्पष्टीकरणं कर्तव्यं, स्पष्टग्रहः प्राप्तव्यः यदि, तर्हि किं भवति स्म, प्रतिदिनस्य स्पष्टग्रहाः न भवन्ति स्म, नाम साप्ताहिकस्पष्टग्रहाः भवन्ति स्म। अस्माकं जन्मसमयः, अस्माकं दिवसाङ्कः वर्तते 23, तर्हि अस्मिन् दिवसाङ्के दशमी तिथिः वर्तते। दशमी इति तिथिः आसीत् शुक्लपक्षस्य। तर्हि शुक्लपक्षस्य तत्र अष्टमी तिथेः तत्र पञ्चाङ्गेषु स्पष्टग्रहाः पूर्वपञ्चाङ्गेषु भवन्ति स्म। यद्वा शुक्लपक्षस्य पूर्णिमा इति तिथेः तत्र स्पष्टग्रहाः भवन्ति स्म, परञ्च अद्यत्वे प्रतिदिनस्य स्पष्टग्रहाः भवन्ति इति अस्ति अत्र विशेषः। तर्हि अत्र धनचालनं ऋणचालनम् इत्यस्य कृते गतैष्यदिवसाद्येन इति सूत्रे उक्तमस्ति। विस्तृतरूपेण अग्रे पठामः। यावदुक्तमस्ति तावत् पठामः। गतैष्यदिवसाद्येन गतिर्विघ्नी खषडहृता। अनेन चालनेन गतचालनं भवतु यद्वा ऋणचालनं भवतु, तेन चालनेन गतिः निघ्नी कर्तव्या इति। गतिः निघ्नी नाम ग्रहस्य गतिः निघ्नी कर्तव्या। निघ्नी नाम गुणनकार्यं कर्तव्यमिति। खषडहृता इति उक्तमस्ति तत्र अद्यैव अग्रे। खपदेन शून्यमिति संख्या गृह्यते। षट् इति पदेन तु षट् संख्या गृह्यते। अंकानां वामतो गति इति नियमेन षष्टिः इति संख्या प्राप्यते। खषडहृता इयं च गतिः अस्माभिः, नाम उभयोः गुणनकार्यं कृत्वा षष्टिः इति संख्यया विभागः कर्तव्यः। विभज्यते यदि तर्हि खषडहृता लब्धम् अंसादिना शोध्यं। लब्धं नाम अस्य फलं यद् आयाति तत्फलं अंसादिना शोध्यम्। इदानीं तत्फलं विविधम् आयाति, विविधं भवितुमर्हति। एकं तु अंशात्मकं फलं, यद्वा कलात्मकं फलं। यदि
चालनम् अंशात्मकम् अस्ति। अंशात्मकं नाम तत्र साप्ताहिक स्पष्टग्रहात् नाम यत्र पञ्चाङ्गेषु साप्ताहिकग्रहाः भवन्ति, तस्मात् अस्माभिः यदि इष्टकालिकग्रह स्पष्ट साधनं कर्तव्यं तर्हि तत्फलम् अंशादिषु आयाति। यदि अंशात्मकं फलं भवति तर्हि अत्र लब्धिः अपि अंशात्मिका भवति। यदि तत्र घट्यात्मकं चालनं भवति तर्हि लब्धिः अपि तत्र कलाविकलात्मिका आयाति। एवं तर्हि लब्धम् अंशादिना शोध्यं। लब्धं यद्वर्तते कृत कार्येण यत् प्राप्तं फलं भवति तत् फलम् अस्माभिः लब्धम् अंशादिना शोध्यं। ग्रहस्य अंशादिकं यद् भवति पंक्तौ, अत्र पंक्तिः नाम किम् इत्यपि ज्ञेयं। पंक्तिः नाम पञ्चाङ्गेषु स्पष्टग्रहाः यस्य कालस्य भवन्ति। यस्य कालस्य पञ्चाङ्गेषु स्पष्टग्रहाः भवन्ति ते ग्रहाः पंक्तिकालिकाः इति उच्यन्ते। लब्धमंशादिना शोध्यं योज्यं स्पष्टो भवेत् ग्रहः। कुत्रचित् योज्यं भवति, योजनकार्यं भवति, कुत्रचित् विशोधनकार्यं भवति। अत्र काठिन्यं स्यात् अस्तु भवतु, परञ्च अत्र अग्रे उदाहरणं करिष्यामः तर्हि क्लेशः न भविष्यति। सरलमस्ति सर्वम् इति पद्यस्य आशयः वर्तते। एवं ततः परम् इतोपि किञ्चित् अस्माभिः चालनविषये ज्ञेयमस्ति। धनचालनं, ऋणचालनं च। आदौ चालनं नाम किमिति अहं वदामि। चालनं नाम यस्य कालस्य पञ्चाङ्गे स्पष्टग्रहः भवति तस्मात् कालात् आरभ्य यस्मिन् समये जातकस्य जन्म अभूत् तत्कालं यावत् मध्ये यः कालः वर्तते सः कालः तत्र चालनपदवाच्यः, चालनम् इति उच्यते। इदानीम् अस्माकं समयः वर्तते 5:04। अस्मिन् समये जातकस्य जन्म अभूत्। तथा च अस्माकं दिवाकर पञ्चाङ्गे अस्माभिः यत् पञ्चाङ्गं स्वीकृतम् अस्ति तत् पञ्चाङ्गं दिवाकर पञ्चाङ्गं। तस्मिन् पञ्चाङ्गे प्रातः 5:30 ग्रहाः स्पष्टाः भवन्ति। ते च ग्रहाः मानक स्पष्टाः भवन्ति। मानक स्पष्टा नाम स्टैण्डर्ड् समय इत्यस्य एव स्पष्टाः भवन्ति। तर्हि अस्माभिः तर्हि 5:30 आरभ्य 5:04 यावत् यः समयः मध्ये आयाति सः समयः चालनम् इति उच्यते। सरलमस्ति, कठिनं नास्ति। अस्तु, तर्हि अत्र पश्यन्तु 5:04 लिखितमस्ति। अस्य तत्र 12 संख्या योजनेन 16 संख्या प्राप्ता। अस्माभिः पूर्वं पठितमस्ति तत्र जन्मसमये किं किं कर्तव्यमिति। ततः परम् अस्माकं 5:30 पङ्क्तिकालः वर्तते पञ्चाङ्गे। तर्हि 5:30 अस्माभिः जन्मान्तकाले विशोधनीयमस्ति। तर्हि समयान्तरमत्र पङ्क्तेः कालात् आरभ्य जातकस्य जन्मसमयं यावत् अत्र 10 होराः किञ्च 35 निमेषाः सम्प्राप्ताः इति। तर्हि अस्य वयं घट्यादिषु परिवर्तनं कुर्मः। एवं तर्हि घट्यादिषु परिवर्तनाय तदेव ढाई इति संख्यया गुणनकार्यं कर्तव्यमस्ति घटीनिर्माणाय। अतः एवं पश्यन्तु अत्र 10 होराः एवं च 35 तत्र निमेषाः लिखिताः। तर्हि अस्याः संख्यायाः पुनः अहम् अत्र लेखनं करोमि, कृतवान् एवं च पुनः ढाई इति वर्तते, अर्धमपि करोमि। द्विगुणितं कृतं ततः परम् अर्धं कृतम्।
आहत्य संयोगः क्रियते यदि तर्हि अत्र षड्विंशतिः घट्यः एवञ्च सप्तविंशतिः कलाः प्राप्यन्ते इति घट्यात्मकधनचालनम् अस्ति। अस्तु, इदानीम् इतोपि प्रश्नः वर्तते, अत्र शङ्का भवति। अस्तु, भवद्भिः चालनम् उक्तं, ज्ञातवन्तः वयम्। इदानीं धनचालनं ऋणचालनम् इति न ज्ञायते किञ्चित्। धनचालनं कदा भवति, ऋणचालनं भवति इति आदौ अवधेयम्। अस्माकं पङ्क्तेः कालः यः वर्तते सः कालः जन्मसमयात् पूर्वमस्ति। नाम अस्माकं जन्मसमयस्य कालः अग्रे अस्ति। अग्रे अस्ति खलु, 5+4 जन्म अभूत्, है न? एवं च अस्माकं पञ्चाङ्गस्थ पङ्क्तिकालः 5:30 वर्तते। तर्हि पञ्चाङ्गस्थ पङ्क्तिकालः पृष्ठे अस्ति, तत्र जन्मसमयकालः अग्रे अस्ति इति सामान्येन ज्ञायते। अतः इदं धनचालनं सरलमस्ति। यदि अग्रे भवति अस्माकं समयः पञ्चाङ्गस्थस्पष्टग्रहात् अस्माकं जन्मसमयः अग्रे भवति तर्हि धनचालनम्। अस्तु, इदानीं यदि अस्माकं जन्म 4 यदि जातं तर्हि ऋणचालनं वक्तव्यम्। अतः अत्र काठिन्यं नास्ति। अस्तु, इदानीम् अत्र पद्यमपि लिखितमस्ति। पद्यस्यापि किञ्चित् पठनं भवतु। पङ्क्तिः श्रेष्ठा भवेदग्रे। पङ्क्तिः नाम पञ्चाङ्गस्थपङ्क्तिः। यथा मया 5:30 पङ्क्तिः स्वीकृता वर्तते। पङ्क्तिः श्रेष्ठात् नाम इष्टकालात्, भवेत् अग्रे, यदि अग्रे भवति तर्हि किं कर्तव्यं? पङ्क्त्याम् इष्टं विशोधयेत्। तर्हि अस्माभिः या पङ्क्तिः अग्रे भवति तस्याः अस्माभिः न्यूना पङ्क्तिः विशोध्यते। विशोधनमपि तदेव शक्यते। अत्र पङ्क्तिः श्रेष्ठात् भवेत् अग्रे। अस्माकं तु पङ्क्तिः अग्रे अस्ति वा पृष्ठे अस्ति? अस्माकं पङ्क्तिस्तु पृष्ठे अस्ति। इष्टकालः अग्रे अस्ति। अतः तच्चालनं ऋणं। तच्चालनं किं भवति? ऋणं। परञ्च अग्रे किं लिखितमस्ति? ज्ञेयं। तच्चालनं ऋणं ज्ञेयम्। एतावत्तु ऋणचालनं किं भवति इति उक्तमस्ति। ततः परं व्यत्यये व्यत्ययं विदुः। व्यत्यये नाम वैपरीत्ये, व्यत्यासे सति नाम यदि पङ्क्तिः श्रेष्ठाद् अग्रे न भवति, नाम पृष्ठे भवति, एवञ्च इष्टकालः अग्रे भवति। सैव स्थितिः अस्माकं गृहीत उदाहरणे वर्तते। तर्हि किं भवति? व्यत्ययं वक्तव्यं। व्यत्ययं नाम यदि ऋणं उक्तमस्ति, ऋणं पूर्वम् उक्तमस्ति, तर्हि व्यत्ययं नाम धनमिति वक्तव्यं, धनचालनं। विदुः नाम वेदज्ञाने जानन्ति इति। एवम् आचार्याः वदन्ति, जानन्ति, ज्ञानं कुर्वन्ति। कस्य ज्ञानं कुर्वन्ति? चालनस्य ज्ञानं कुर्वन्ति। धनचालनम् उत ऋणचालनमिति। तर्हि इदं स्पष्टं, धनचालनं यद्वा ऋणचालनमिति। अत्र इतोपि एकम् अवधेयं। ग्रहाः तत्र वक्रिणः अपि भवन्ति, एवञ्च मार्गिणः अपि भवन्ति। नाम सूर्यचन्द्रमसौ सर्वदा मार्गिणौ भवतः, एवञ्च राहुकेतु सर्वदा वक्रिणौ भवतः। अवशिष्टाः 5 ग्रहाः वर्तन्ते, ते कदाचित् वक्राः भवन्ति, कदाचित् वक्रिणः भवन्ति, कदाचित् ते मार्गिणः भवन्ति इति। अयं क्रमः यः वर्तते, अस्माभिः यः विधिः पठितः, अयं विधिः तत्रैव प्रयुज्यते यत्र ग्रहाः मार्गिणः भवन्ति, एवञ्च यत्र ग्रहाः वक्रिणः भवन्ति तत्रापि प्रयुज्यते। परञ्च
यत् फलम् अत्र आयाति अनेन सूत्रेण यत् कार्यं क्रियते गणितकार्यं तस्मात् परं यत् फलम् आयाति तत् फलं यदि ऋणचालनम् अस्माकं सविधे आयातम् अस्माभिः ऋणचालनं प्राप्तं राहुग्रहस्य स्पष्टीकरणं कर्तव्यं सः वक्री भवति तर्हि किं कर्तव्यं तर्हि तत्र यदि ऋणचालनम् आयातमस्ति अथवा आगतमस्ति तर्हि धनचालनं कर्तव्यमस्ति विपरीतमस्ति परञ्च मार्गीग्रहेषु तु तत्र तु धनमस्ति तर्हि धनमेव कर्तव्यं भवति कुत्र कर्तव्यम् इति वयम् अग्रे ज्ञास्यामः नो चेत् तत्रैव वदामि पङ्क्तिस्थग्रहः पञ्चाङ्गे यः भवति सार्धपञ्चवादनस्य पञ्चाङ्गे स्पष्टग्रहः भवति तस्मिन्नेव स्पष्टग्रहे अंशादिषु इदं फलं सोध्यं भवति यद्वा विसोध्यं भवति तस्मात् ग्रहस्पष्टीकरणं जायते स्पष्टग्रहः आयाति इति अस्तु।